ओं श्री गुरुभ्यो नमः हरि ओं अनन्तकल्याणगुणैकराशिम् अशेषदोषोज्झितमप्रमेयं मुमुक्षुभिस्सेव्यमनन्तसौख्यप्रदं रमेशं प्रणमामि नित्यं श्रीशपादाम्बुजासक्तः करुणापूरशीतलः मध्वाख्यो मृदुंशो मे सन्तापान् हन्तु सन्ततम् आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तर्कताण्डवग्रन्थोक्तरीत्या सिद्धान्ते योग्यतापदार्थः कः, तस्य लक्षणं किम् इत्युच्यते। एवं मणिकारोक्तलक्षणस्य खण्डनपूर्वकं सिद्धान्ते योग्यतापदार्थः कः इत्युच्यते। तत्र मणिकारैः एव अनेकाः पक्षाः खण्डिताः। नाम सजातीये अन्वयदर्शनं योग्यता इति केषाञ्चित् पक्षः, तस्य तावत् अनाप्तवाक्ये नाम यत्र च जलमेव नास्ति तत्र जलेन सिञ्चति इति यदा प्रयुक्तं तत्र तद्वाक्यम् अयोग्यमेव। किन्तु तत्र सजातीय अन्वयदर्शनम् इति या योग्यता उक्ता तत्रापि अस्ति इति अतिव्याप्तिर्भवति। अतः मणिकारैः लक्षणम् उक्तम् एकपदार्थसंसर्गे अपरपदार्थनिष्ठ अत्यन्ताभावप्रतियोगित्वप्रमा विशेष्यत्वाभावः इति। समन्वयस्तावत् जलेन सिञ्चति इति आप्तोक्तवाक्ये समन्वयस्तावत् एकपदार्थसंसर्गः इत्यनेन जलसंसर्गः स्वीक्रियते। तत्र जलसंसर्गः नाम जलेन इत्यत्र तृतीयाया अस्ति, तस्याः अर्थः करणत्वमर्थः। तथा च जलस्य सेकस्य च अन्वयः नाम मध्ये विद्यमानः संसर्गः करणकत्वं संसर्गः भवति। तथा च जलकरणकत्वम् इदानीं जलसंसर्गः इत्यनेन जलकरणकत्वस्य लाभः भवति। तस्य नाम जलकरणकत्वस्य एकपदार्थसंसर्गे जलकरणकत्वे अपरपदार्थः भवति इदानीं सेकपदार्थः तन्निष्ठ अत्यन्ताभावः इत्यनेन अत्यन्ताभावप्रतियोगित्वप्रकारक प्रमा इत्यनेन सेकः जलकरणकत्वाभाववान् अथवा जलकरणकत्वं सेकनिष्ठ अत्यन्ताभावप्रतियोगी इत्याकारक प्रमा स्वीकर्तव्या, किन्तु सा प्रमा न भवति। कुतः इति चेत् सेके जलकरणकत्वं नास्ति इत्यन्ताभावः न लभ्यते। अतः सेकनिष्ठ अत्यन्ताभावप्रतियोगित्वप्रकारक प्रमा इति वक्तुं न शक्यते। किन्तु वह्निकरणकत्वं नास्ति इत्यन्ताभावः लभ्यते सेके, तत्प्रतियोगित्वप्रकारक प्रमा सेकः वह्निकरणकत्वाभाववान् इत्याकारक प्रमा। तद्विशेष्यत्वं तावत् वह्निकरणकत्वे लभ्यते, तदभावः जलसंसर्गे नाम जलकरणकत्वे लभ्यते इति। जलकरणकत्वे एतादृशयोग्यता अस्ति इति तद्वाचकं यद् पदं तद्बोधकं यद् वाक्यं तत्र तावत् योग्यता अस्ति इति मणिकारैः सिद्धान्तितं। तत्र शङ्का भवति, एकपदार्थे अपरपदार्थ इत्यत्र पदार्थयोः एकत्वम् अपरत्वं च विशेषणं दत्तं। तत्र तावत् अपरत्वं यदा विशेषणं दत्तं तर्हि प्रमेयत्वे प्रमेयत्वमिति प्रयोगः अस्ति, साधुप्रयोगः। तत्र तावत् प्रमेयत्वे प्रमेयत्वम् इत्यत्र प्रमेयत्वयोः ऐक्यात् एकपदार्थसंसर्गे अपरपदार्थ इति अप्रसिद्धः भवति। तत्र अपरपदार्थः अप्रसिद्धः इति कृत्वा नाम अपरत्वघटितयोग्यतायाः तत्र समन्वयाभावात् तद्वाक्यम् अयोग्यं स्यादित्यापत्तिः भवति। यदि च एकपदार्थः इत्यत्र पदे एव एकत्वम् अपरत्वं च विशेषणम् इत्युच्यते तर्हि प्रमेयत्वे प्रमेयत्वम् इत्यत्र शब्दयोः भेदसद्भावात् तत्र प्रमेयत्वे प्रमेयत्वम् इत्यत्र प्रमेयत्वे इत्यनेन अस्य शब्दः एतत् शब्दः प्रमेयत्वे प्रमेयत्वम् इत्यत्र प्रमेयत्वम् इत्यनेन भेदः तस्य अस्ति इति कृत्वा तत्र एकपदार्थसंसर्गे अपरपदार्थनिष्ठ अत्यन्ताभावप्रतियोगित्वप्रकारक प्रमाविशेष्यत्वाभावरूपयोग्यता सम्भवति इति तत्र समन्वयः क्रियते चेदपि गाम् इत्यत्र तावत् क्लेशः भवति। सिद्धान्ते गाम् इति एकमेव पदं, तत्र सुप्तिङन्तस्यैव पदत्वं स्वीक्रियते इति कृत्वा गाम् इत्यत्र तावत् गाम् इति पदं प्रकृत्यर्थान्वितस्वार्थबोधकं भवति। नाम कर्मत्वं गोनिष्ठम् इत्येव शाब्दबोधः। तत्र निष्ठत्वरूप अन्वयः गोपदार्थस्य एवं कर्मत्वस्य च प्रतीयते। तत्र गाम् इत्यत्र निष्ठत्वसम्बन्धः यः अस्ति तत्र तद्विद्यमानत्वात् अस्य वाक्यस्य योग्यता सम्पादनीया, किन्तु अस्य वाक्यस्य योग्यत्वं न स्यादित्यापत्तिः भवति। कुतः इति चेत् पूर्वं पदे अपरत्वं विशेषणं दत्तम्, इदानीं
पदमेव एकमेव पदमस्ति पदान्तरं नास्ति इति कृत्वा अपरं पदम् अत्र अप्रसिद्धं भवति इति इदं पदं यदस्ति गाम् इति पदम् इदं योग्यम् अत्र योग्यत्वं न स्यात् इदं पदम् अयोग्यं स्यादित्यापत्तिः भवति। अतः भवता यदि पदशब्दः नाम एकपदार्थसंसर्गे अपरपदार्थ इत्यत्र पदशब्दः यदा शब्दस्वरूप शब्द इत्यर्थः स्वीक्रियते पदशब्दस्य तर्हि गाम् इत्यत्र तावत् शब्दद्वयमस्ति एकः प्रकृतिवाचकशब्दः अपरः प्रकृतिशब्दः एकः प्रत्ययशब्दः एकः अस्ति। तत्र तावत् एकपदार्थ इत्यत्र एकशब्दार्थः इति स्वीकृतः तर्हि एकशब्दार्थः इदानीं भवति नाम कर्मत्वरूप अम् इति प्रत्ययार्थः भवति तत्र तावत् अपरशब्दार्थः इत्यनेन गोशब्दार्थः भवति तस्य च अन्वयः भवति इति तत्र योग्यता सम्पाद्यते चेदपि तत्र लट् प्रत्ययः स्वीक्रियते। लट् प्रत्ययस्थले लट् प्रत्ययस्य तावत् वर्तमानत्वान्वितकृतिः लट् प्रत्ययस्य अर्थः इत्युच्यते। तत्र लट् प्रत्ययस्थले शब्दोऽपि एक एव अतः एकपदार्थसंसर्गे अपरपदार्थ इत्यत्र पुनः अपरपदार्थः तत्र अप्रसिद्धः भवति। यदि च तत्रापि तिङ्त्वेन रूपेण तावत् कृतिः बुध्यते एवं लट्त्वेन रूपेण वर्तमानत्वं यदा बुध्यते इत्युक्त्वा शब्दयोः भेदः तथा धर्मभेदेन शब्दयोः भेदः यदा भेदः सम्पाद्यते तर्हि अयं क्लेशः भवति। द्रव्यं संयोगी इति प्रयोगः अस्ति तत्र तावत् अयं साधुप्रयोगः अत्र क्लेशः भवति। कः इति चेत् इदानीम् एकपदार्थसंसर्गः इत्यनेन संयोगस्य संसर्गः स्वीक्रियते तत्र अपरपदार्थः भवति द्रव्यरूपपदार्थः तन्निष्ठ अत्यन्ताभावप्रतियोगित्वप्रकारक प्रमा इत्यनेन द्रव्यं संयोगः द्रव्यनिष्ठ अत्यन्ताभावप्रतियोगी इत्याकारक प्रमा स्वीक्रियते। तत्र द्रव्ये संयोग तदभावयोः सद्भावात् तत्प्रतियोगित्वप्रकारक प्रमा विशेष्यत्वमेव संयोगसंसर्गे अस्ति तदभावः नास्ति इति अस्य वाक्यस्य अयोग्यत्वं स्यात्। यदि च योग्यता घटित अत्यन्ताभावे प्रतियोगी वैयधिकरण्यम् अथवा प्रतियोगी विरोधित्वं निवेश्यते अथवा व्याप्यवृत्तित्वं वा निवेश्यते तर्हि अस्य वारणं भवति। कुतः चेत् द्रव्यनिष्ठ अत्यन्ताभावः संयोग अत्यन्ताभावः व्याप्यवृत्तिः न भवति अथवा प्रतियोगी विरोधी न भवति इति कृत्वा तस्य वारणम् क्रियते चेदपि गन्धप्रागभावसमानकालीनो घटः गन्धवान् इति वाक्यमस्ति इति वाक्यं नास्ति अस्य च साधुत्वं स्यादित्यापत्तिः भवति। कुतः इति चेत् गन्धप्रागभावसमानकालीनो घटः गन्धवान् इत्यत्र तावत् गन्धे गन्धप्रागभावसमानकालीनत्वसामानाधिकरण्यं गन्धे बाधितं किन्तु अस्य वाक्यस्य योग्यत्वं स्यादित्यापत्तिः भवति। कुतः इति चेत् तत्र प्राचीनैः तावत् गन्धप्रागभावाधिकरणे अत्यन्ताभावः नाङ्गीक्रियते इति कृत्वा गन्धप्रागभावसमानकालीन घटनिष्ठ अत्यन्त इदानीम् एकपदार्थसंसर्गः इत्यनेन गन्धपदार्थसंसर्गः स्वीक्रियते तत्र अपरपदार्थः भवति गन्धप्रागभावसमानकालीन घटपदार्थः तन्निष्ठ अत्यन्ताभावः इत्यनेन गन्ध अत्यन्ताभावः स्वीकर्तव्यः किन्तु गन्ध अत्यन्ताभावः गन्धप्रागभावाधिकरणे न भवति इति कृत्वा उदासीनः कश्चन अभावः तत्प्रतियोगित्वप्रकारकप्रमाविशेष्यत्वमपि उदासीनपदार्थे भवति। विशेष्यत्वाभावश्च गन्धप्रागभावसमानकालीन घटे अथवा गन्धसंसर्गे लभ्यते इति कृत्वा अस्य वाक्यस्य योग्यत्वं स्यादित्यापत्तिः भवति। अतः एतादृशदोषवारणाय मणिकारोक्तलक्षणं परित्यज्य सिद्धान्तोक्तरीत्या नाम प्रतीतान्वयस्य प्रमाणविरोधाभावः योग्यता इत्युच्यते। यत्र च इदानीं पयसा सिञ्चति अथवा जलेन सिञ्चति इति वाक्ये तावत् प्रतीतान्वयः यः अस्ति नाम करणकत्वरूप अन्वयः जलस्य एवं सेकस्य च तत्र प्रमाणविरोधः यदा भवेत् तर्हि इदं वाक्यम् अयोग्यं स्यात्। अत्र तावत् प्रमाणविरोधः कोऽपि नास्ति इति कृत्वा अस्य वाक्यस्य योग्यत्वं भवति। एवं वह्निना सिञ्चति इति वाक्ये तावत् प्रतीतान्वयस्य अन्वयविरोधः अस्ति। कुतः इति चेत् सेकः वह्निकरणकत्वाभाववान् इत्याकारक बाधज्ञानसद्भावात् प्रतीतान्वये प्रमाणविरोधः अस्ति इति कृत्वा प्रमाणविरोधाभावरूपयोग्यता नास्ति इति तत्र समन्वयः क्रियते। एवं वह्निना सिञ्च इति वाक्ये योग्यत्वमपि वार्यते इति मणिकारोक्तलक्षणं दूषितम्। अद्यतन अनुवादं समापयामि।